उद्धर्षय। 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 मघवन्नायुधान्। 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 उद्धर्षय मघवन्नायुधान्। उद्धर्षय मघवन्नायुधान्। उद्धर्षय मघवन्नायुधान्। उद्धर्षय मघवन्नायुधान्। उद्धर्षय मघवन्नायुधान्। उद्धर्षय मघवन्नायुधान्। युत्सत्त्वनाम्। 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 मामकानाम्। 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 महागुंसि। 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 युत्सत्त्वनां मामकानाम्। युत्सत्त्वनां मामकानाम्। युत्सत्त्वनां मामकानां महागुंसि। युत्सत्त्वनां मामकानां महागुंसि। युत्सत्त्वनां मामकानां महागुंसि। युत्सत्त्वनां मामकानां महागुंसि। उद्धर्षय मघवन्नायुधान् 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 युत्सत्त्वनां मामकानां महागुंसि। उद्वृत्रहन्। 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 वाजिनां। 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 उद्वृत्रहन् वाजिनां। उद्वृत्रहन् वाजिनां। उद्वृत्रहन् वाजिनां। उद्वृत्रहन् वाजिनां। वाजिनान्। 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 उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। युद्रथानान्। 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 जयतामेतु घोषः। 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 युद्रथानां जयतामेतु घोषः। युद्रथानां जयतामेतु घोषः। युद्रथानां जयतामेतु घोषः। युद्रथानां जयतामेतु घोषः। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। उद्वृत्रहन्वाजिनो वाजिनान्। युद्रथानां जयतामेतु घोषः। उद्वृत्रहन्वाजिनो वाजिनान्। युद्रथानां जयतामेतु घोषः। उद्वित्रहन्वाजिनो वाजिनान्। युद्रथानां जयतामेतु घोषः। उद्वृत्रहन्वाजिनो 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 वाजिनान्। युद्रथानां जयतामेतु घोषः। धर्षय मघवन्नायुधान् युत्सत्त्वनां मामकानां महापुंसि। उद्वृत्रहन्वाजिनो वाजिनान्। युद्रथानां जयतामेतु घोषः। उद्धर्षय मघवन्नायुधान् युत्सत्त्वनां मामकानां महागुंसि। उद्वृत्रहन्वाजिनो वाजिनान्। युद्रथानां जयतामेतु घोषः। उपप्रेत जयता। उपप्रेत जयता। उपप्रेत जयता। उपप्रेत जयता। उपप्रेत जयता। उपप्रेत। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सत। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सत। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। उद्धर्षय मघवन्नायुधायुत्सत्त्वनां मामकानां महाकंसे। उद्वृत्रहन्वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सत। उद्धर्षय मघवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसि। उद्वृत्तहन्वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। उद्धर्षय मघवन्नायुधान्युत्सत्त्वनां मामकानां महापुंसे। उद्वृत्तहन्वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः। उपप्रेत जयता नरस्थिरा वः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना धृष्या यथा सथ। आशुशिशानो वृषभो न युध्मो घना घनः क्षोभणश्चर्षणीना। संक्रन्दनो निमिष एकवीरः शतगुंसेन अजयत् साकमिन्द्रः। संक्रन्दनेन निमिषेण जिष्णुना युत्कारेण दुश्चवनेन दृष्टुना। तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा। स इषुहस्तै शनिषङ्गिभिर्वशे सज्ञस्रष्टा स युध इन्द्रो गणेन। सगुं सृष्टजित् सोमपाबाहुषर्ध्योर्ध्वदन्वा प्रतिहिता विरस्ता। बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः। प्रभञ्जन् सेनाः प्रमृणो युधा जयन्नस्माकमेत्यवितारथानाम्। गोत्रविदङ्गो विदं वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा। इमगुं सजाता अनुवीरयध्वमिन्द्रगुं सखायो नुसगुं रभध्वम्। विज्ञायस्तवीरः प्रवीरः सहस्वान् वाजी सहमान उग्रः। अभिवीरो अभिसत्त्वा सहोजा जैत्रमिन्द्ररथमातिष्ठ गोवित। अभिगोत्राणि सहसागाहमानो धायो वीरः शतमन्युरिन्द्रः। दुश्चवणः पृतनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुत्सु। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः। देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे। इन्द्रस्य वृष्णो वरुणस्य राज्ञा आदित्यानां मरुतागुं शर्द उग्रम्। महामनसां भुवनच्यवानान् घोषो देवानां जयतामुदस्तात्। अस्माकमिन्द्रः समितेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु। अस्माकं वीरा उत्तरे भवन्त्वस्मानु देवा अवताहवेषु। उद्धर्षय मघवन्नायुधायुत्सत्त्वनां महाकंसे। उद्वृत्रहन् वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः। उपप्रेत जयता नरस्थिरावः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना दृश्या यथा सत। आशुशिशानो वृषभो न युध्मो घना घनः शोभनश्चर्षणीनाम्। सङ्क्रन्दनो निमिष एक वीरश्शतगुंसेन अजयत् साकमिन्द्रः। सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण जिश्चवणेन धृष्णुना। तदिन्द्रेण जयत तत्सह द्वंयुधो नर इषुहस्तेन वृष्णा। स इषुहस्तैः सनिषङ्घिभिर्वशी सग्स्रष्टा सयुध इन्द्रो गणेन। सगुंसृष्टचित्सोमपाबाहु शर्द्योऽध्वदन् वा प्रतेद विरस्ता। बृहस्पते परिदीयारतेन रक्षोहामित्रागुम् अपबाधमानः। प्रभञ्जन्सेन प्रमृणो युधा जयन्नस्माकमेध्यविदारधाना। गोत्रविदङ्गो विदं वज्रबाहुं जयन्तमज्म प्रमृणन्तमोजसा। इमगुं स जाता अनुवीरयध्वमिन्द्रगुं सखायोऽनुसगुं प्रभध्वम्। बलविज्ञायस्तविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः। अभिवीरो अभिसत्त्वा सहोजाजैत्रमिन्द्ररथमादिष्ट गोवित। अभिगोत्राणि सहसागाहमानो दायो वीरः शतमन्युरिन्द्रः। दुश्चवणः प्रदनाषाढयुध्योऽस्माकगुंसेन अवतु प्रयुप्सु। इन्द्र आसान्नेता बृहस्पतिर्दक्षिणा यज्ञः पुर एतु सोमः। देवसेना नाम विभञ्जतीनां जयन्तीनां मरुतो यन्त्वग्रे। इन्द्रस्य विष्णो वरुणस्य राज्ञ आदित्यानां मरुतागुं शर्द उग्रम्। महामनसां भुवनच्यवानान् घोषो देवानां जयतामुधस्थात्। अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु। अस्माकं वीरा उत्तरे भवन्त्वस्मानु देवा अवताहवेषु। उद्धर्षय मघवन्नायुधान्युत्सत्त्वनां मामकानां महागुंसि। उद्वृत्तहन् वाजिनां वाजिनान्युद्रथानां जयतामेतु घोषः। उपप्रेत जयता नरस्थिरावः सन्तु बाहवः। इन्द्रो वः शर्म यच्छत्वना दृश्या यथा सथ। आशुशिशानो वृषभो न युध्मो घना घनः क्षोभणश्चर्षणीनाम्। सङ्क्रन्दनो निमिष एकवीरः शतगुंसेन अजयत् साकमिन्द्रः। सङ्क्रन्दनेनानिमिषेण जिष्णुना युत्कारेण दुश्चवनेन धृष्णुना। तदिन्द्रेण जयत तत्सह द्वैयुधो नर इषुहस्तेन वृष्णा। सैषु हस्तै सनिषङ्गिभिर्वशे सर्गस्रष्टा सयुध इन्द्रो गणेन सगुंशिष्यजित् सोमपाबाहुषर्ध्यो ददन्वा प्रतिहिताभिरस्ता बृहस्पते परिदीयारथेन रक्षोहामित्रागुम् अपबाधमानः प्रभञ्जन्सेन प्रमृणो युधा जयन्नस्माकमेद्यविदारधाना गोत्रविदङ्गो विदौ वज्रबाहुञ्जयन्तमज्म प्रमृणन्तमोजसा इमगुं स जाता अनुवीरयद्वमिन्द्रगुं सखायो नुसगुं रभध्वम् बलविज्ञाय सविरः प्रवीरः सहस्वान् वाजी सहमान उग्रः अभिवीरो अभिसत्त्वा सहोजा चैत्रमिन्द्ररथमादिष्ट गोवित अभिगोत्राणि सहसागाहमानो धायो वीरः शतमन्नुरिन्द्रः दुश्चवणः पृतनाषाढयुज्योऽस्माकगुंसेन अवतु प्रयुत्सु इन्द्र आसान्नेता बृहस्पते दक्षिणा यज्ञः पुर एतु सोमः देवसेनानामभिभञ्जतीनाम् जयन्तीनाम् मरुतो यन्त्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानाम् मरुतो गुंशर्ध उग्रम् महामनसाम् भुवनच्चवानाम् घोषो देवानाम् जयतामुधस्तात् अस्माकमिन्द्रः समृतेषु ध्वजेष्वस्माकं या इषवस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्त्वस्मानुदेवा अवताहवेषु उद्धर्षय मघवन्नायुधान् युत्सत्त्वनाम् मामकानाम् महापुंसे उद्वृत्तहन्वाजिनाम् वाजिनाम् युध्यथानाम् जयतामेतु घोषः उपप्रेत जयता नरस्थिरावः सन्तु बाहवः इन्द्रो वः शर्म यच्छत्वना दृश्या यथा सथ।